इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। अमितशाहेनोक्तं यत् असमराज्ये अवैध प्रवासिनां संख्यां नैयून्यम् आपादितम्। भारतं श्रीलंकादेशे लोकतन्त्रस्य स्थिरतायाः आर्थिक परिष्कारस्य च सम्पूर्ण समर्थनं करोति। अपि च भारत ओमानयोः संयुक्तायोगस्योपवेशनम् अद्य नवदिल्ल्यां भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थयन्ते यत् सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमितशाहः उक्तवान् यत् असमे विगतेषु षड्वर्षेषु महत्वपूर्ण प्रगतिः विकासश्च अभवत्। सः उक्तवान् यत् असमस्य जनैः राज्यविकासाय प्रधानमन्त्रिणा नरेन्द्रमोदिना अथ च मुख्यमन्त्रिणा हिमन्त बिस्वा सरमा इत्यनेन समुत्थापितानां पदक्षेपानां सम्पूर्णतया समर्थनं कृतमस्ति। श्रीशाहः ह्यः गुवाहाट्यां हिमन्त बिस्वा सरमा प्रशासनस्य प्रथम वर्ष पूर्त्यवसरे आयोजिते एकस्मिन् कार्यक्रमे स्वीय वक्तव्यं प्रदत्तवान्। सः उक्तवान् यत् प्रथमं असमराज्यम् उग्रवादं हिंसां चेति गतिविधिभ्यः ज्ञायते स्म, किन्तु नरेन्द्रमोदिनः प्रधानमन्त्री पदे आरूढे सति राज्ये चतुर्दिक् प्रगतिः सञ्जाता। श्रीशाहः उक्तवान् यत् विगतेषु षड्वर्षेषु असमराज्ये अवैध प्रवासीनां संख्यां नैयून्यम् आपादितम्। सः उक्तवान् यत् प्रधानमन्त्री मोदी पूर्वोत्तर क्षेत्रस्य विकासे विशेषावधानं प्रददाति। सः उक्तवान् यत् श्रीमोदिना अस्य क्षेत्रस्य 50 वारं यात्रा कृता। विगतेषु षड्वर्षेषु 9,000+ उग्रवादिनः शस्त्रं त्यक्तवन्तः। कार्यक्रमेऽस्मिन् केन्द्रीय मन्त्री सर्बानन्द सोनोवालः, रामेश्वर तेली च उपस्थितौ आस्ताम्। भारत श्रीलंका देशे लोकतन्त्रस्य स्थिरतायाः आर्थिक परिष्कारस्य च सम्पूर्ण समर्थनं करोति। श्रीलंकायाः घटनाक्रममालक्ष्य विदेश मन्त्रालयस्य प्रवक्ता अरिन्दम बागचीः उक्तवान् यत् भारतं प्रतिवेशी प्रथमम् इति स्वीय नीतिं निध्याय अस्मिन् वर्षे श्रीलंका देशाय 3.5 अर्बुद डॉलरात्मक राशि प्रदत्तवान्। सः उक्तवान् यत् भारतं भोजनम् औषधं चेति आवश्यक वस्तून्यपि श्रीलंका देशाय प्रेषयति। श्रीबागची उक्तवान् यत् भारतं सर्वदा लोकतांत्रिक प्रक्रिया माध्यमेन श्रीलंकायाः जनानां समस्याः समाधातुं समर्थनं यथावस्थमेव करिष्यति। भारत ओमानयोः संयुक्तायोगस्योपवेशनम् अद्य नवदिल्ल्यां भविष्यति। अस्योपवेशनस्य सह अध्यक्षतां वाणिज्योद्योग मन्त्री पीयूष गोयलः, ओमानस्य वाणिज्योद्योग निवेश संवर्धन मन्त्री कैस बिन मुहम्मद अल युसेफश्च करिष्यतः। राष्ट्रपतिः रामनाथ कोविन्दः ह्यः नवदिल्ल्यां राष्ट्रपति भवने आयोजिते अस्य वर्षस्य रक्षा अलंकरण समारोहे वीरता पुरस्कारान् प्रदत्तवान्। तेन वीरतां साहसं कर्तव्यञ्च प्रति समर्पण प्रदर्शित करणार्थाय सशस्त्र बलानां कर्मेभ्यः 13 शौर्य चक्राणि प्रदत्तानि। अपि च तेन असाधारण कार्याय विशिष्ट सेवायै च 14 परम विशिष्ट सेवा पदकानि, 4 उत्तम युद्ध सेवा पदकानि, 24 अति विशिष्ट सेवा पदकानि च प्रदत्तानि। देशे साम्प्रतं यावत् 65,90,100+ कोटितोप्यधिकानि कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः 7,00,000+ एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। आईपीएल इति विंशति प्रतिविंशति क्रिकेट प्रतिस्पर्धायां ह्यः पुणे नगरे एमसीए क्रीडांगणे गुजरात टाइटन्स इत्यनेन दलेन लखनऊ सुपर जॉयंट्स इत्येतत् दलं 62 धावनांकैः पराजितम्। अद्य सायं 7:30 नवी मुंबईस्थ डीवाई पाटिल क्रीडांगणे राजस्थान रॉयल्स दलं दिल्ली कैपिटल्स दलं सम्मुखी करिष्यति। इति वार्ताः।